ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇವತ್ತು ನಾವು ಕೇಳುತ್ತಿರುವ ಮಂತ್ರ ಸಾಧಾರಣವಾದ ಮಂತ್ರವಲ್ಲ ಇದು ಸಾಕ್ಷಾತ್ ಗಣೇಶ ದೇವರ ತಂದೆ ಮಹೇಶ್ವರ ದೇವರು ಉಮಾ ಅಂದರೆ ಪಾರ್ವತಿ ಮಾತೆಗೆ ಹೇಳಿರುವ ಮಂತ್ರ ಈ ಮಂತ್ರ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು ಮತ್ತು ನಲವತ್ತ ಎಂಟು ದಿನಗಳಲ್ಲಿ ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಆದರೆ ಫಲ ಪಡೆಯಲು ಶ್ರದ್ಧೆ ಭಕ್ತಿ ಹಾಗೂ ದೇವರ ಮೇಲೆ ನಂಬಿಕೆ ಇರುವುದು ಮುಖ್ಯ ಈ ಮಂತ್ರ ನಮಗೆ ಶ್ರೀಕೃಷ್ಣಯಾಮಲ ತಂತ್ರದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಹಾಗೂ ಈ ಮಂತ್ರದ ಹೆಸರು ಋಣಹರ್ತ ಗಣೇಶ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ನಲವತ್ತ ಎಂಟು ದಿನಗಳ ಕಾಲ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಎಲ್ಲ ರೀತಿಯ ಋಣದಿಂದ ತುಂಬಾ ಬೇಗ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಸಕಲ ಕಾರ್ಯ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ ಆಪತ್ತಿನಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ವಾಂಚಿತ ಫಲ ಅಂದರೆ ಮನದಾಸೆಗಳು ಈಡೇರುತ್ತವೆ ಮತ್ತು ಭೂತ ಪ್ರೇತ ಪಿಶಾಚಿಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ನಿಮಗೆ ನಂಬಿಕೆ ಇಲ್ಲದಿದ್ದರೆ ಈ ಮಂತ್ರವನ್ನು ನಲವತ್ತ ಎಂಟು ದಿನಗಳ ಕಾಲ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ ನೋಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಬೆಳ್ಳುಳ್ಳಿ ಮನೆಯಲ್ಲಿ ಉಪಯೋಗಿಸುವ ಸಾಮಾನ್ಯ ಪದಾರ್ಥ ಈ ಬೆಳ್ಳುಳ್ಳಿ ಉಬ್ಬಸ ರೋಗಕ್ಕೆ ತುಂಬಾ ಉಪಯುಕ್ತವಾಗಿದೆ ಉಬ್ಬಸ ರೋಗಿಗಳು ಈ ರೀತಿ ಮಾಡಿ ಮೂರರಿಂದ ನಾಲ್ಕು ಬೆಳ್ಳುಳ್ಳಿ ತೊಳೆಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಅದರ ಸಿಪ್ಪೆಯನ್ನು ತೆಗೆಯಿರಿ ನಂತರ ಅದನ್ನು ಒಂದು ಲೋಟ ಹಾಲಿನಲ್ಲಿ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಎಂಟರಿಂದ ಹತ್ತು ನಿಮಿಷಗಳ ಕಾಲ ಬೇಯಿಸಿ ಆನಂತರ ಈ ಬೆಳ್ಳುಳ್ಳಿ ತೊಳೆಗಳನ್ನು ತಿನ್ನಿ ಈ ರೀತಿ ಪ್ರತಿದಿನ ಮಾಡುವುದರಿಂದ ಉಬ್ಬಸ ಉಲ್ಬಣಗೊಳ್ಳುವುದಿಲ್ಲ ಹಾಗೂ ಗುಣಮುಖವಾಗುತ್ತದೆ ಬೆಳ್ಳುಳ್ಳಿ ತೊಳೆಗಳನ್ನು ಹಾಲಿನಲ್ಲಿ ಬಿಸಿ ಮಾಡುವುದರಿಂದ ಬೆಳ್ಳುಳ್ಳಿಯು ಶುದ್ಧವಾಗುತ್ತದೆ ಮತ್ತು ಅದರ ಉಷ್ಣತೆ ಹಾಗೂ ತೀಕ್ಷ್ಣತೆ ಕಡಿಮೆಯಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಗಣೇಶಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಓಂ ಗಣೇಶ ಋಣಂ ಹುಂ ನಮಃ ಫಟ್ ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट्फ् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दीवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट्फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट्फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ ऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेश छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशरुणं छिन्दीवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं हुं नमः फट्फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् फट् ओ छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं छिन्दिवरेण्यं हुं नमः फट् ॐ गणेशरुणं गणेशऋणं हुं नमः फट् फट्